अभिरामी स्तोत्रम्। नमस्ते ललिते देवी श्रीमत्सिंहासनेश्वरी भक्तानामिष्टदे मातः अभिरामी नमोऽस्तु ते। चन्द्रोदयं कृतवती ताटङ्गेन महेश्वरी आयुर्देहि जगन्मातः अभिरामी नमोऽस्तु ते। सुधाघटेश श्रीकान्ते शरणागतवत्सले आरोग्यं देहि मे नित्यमभिरामी नमोऽस्तु ते। कल्याणि मङ्गलं देहि जगन्मङ्गलकारिणि ऐश्वर्यं देहि मे नित्यम् अभिरामी नमोऽस्तु ते। चन्द्रमण्डलमध्यस्थे महात्रिपुरसुन्दरी श्रीचक्रराजनिलये अभिरामी नमोऽस्तु ते। राजीवलोचने पूर्णे पूर्णचन्द्रविदायिनि सौभाग्यं देहि मे नित्यम् अभिरामी नमोऽस्तु ते। गणेशस्कन्दजननी वेदरूपे धनेश्वरी विद्यां च देहि मे कीर्तिम् अभिरामी नमोऽस्तु ते। सुवासिनी प्रिये मातः सौमाङ्गल्यविवर्धिनी माङ्गल्यं देहि मे नित्यम् अभिरामी नमोऽस्तु ते। मार्कण्डेय महाभक्त सुब्रह्मण्य सुपूजिते श्रीराजराजेश्वरी त्वं ह्यम् अभिरामी नमोऽस्तु ते। सान्निध्यं कुरु कल्याणि मम पूजा गृहे शुभे बिम्बे दीपे तथा पुष्पे हरिद्रा कुङ्कुमे मम अभिराम्याम् इदं स्तोत्रं यः पठेत् स्त्रीसन्निधौ आयुर्बलं यशो वर्चो मङ्गलं च भवेत् सुखम् इति अभिरामी स्तोत्रं सम्पूर्णम्।